भावनायाः धातुवाच्यत्वे साधकान्तरम् उच्यते भूषणसारे। किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किंच क्रियावाचकतां विना साधुत्वमेव न कारिकाम्। कार्यम् इत्यत्र ऋहलोर्ण्यत् इति कर्मणि ण्यत्, पचनीयम् इत्यादौ च अनीयर्, आदिना ज्योतिष्टोमयाजीत्यादौ करणे उपपदे कर्तरिणिः निनिः, एते च क्रियायोगमन्तरेण असन्तः तद्वाच्यतां बोधयन्ति। विना क्रियां कारकत्वासम्भवेन तद्वाचकप्रत्ययस्याप्यसम्भवात्। किं कार्यं प्रश्नः। तत्र कार्यम् इति प्रयोगः। कार्यम् इत्यत्र ण्यत् प्रत्ययः, ऋहलोर् ण्यत् इति सूत्रेण ण्यत् प्रत्ययः। ण्यत् प्रत्ययस्य अर्थः कर्म। कर्म कारकं भवति, एवञ्च कारकस्य अन्वयः कुत्र? पचनीयम् इत्यत्र अनीयर्, कर्मणि अनीयर् प्रत्ययः पचनीयम्। इत्यादि दृष्टं हि कृत्स्वपि, कृत्सु एतादृशशब्दाः दृष्टाः। कार्यं पचनीयम् इत्यादयः शब्दाः सन्ति। ज्योतिष्टोमयाजी इत्यादयः अन्येपि प्रयोगाः सन्ति। तत्र ज्योतिष्टोमेन इष्टवानेव ज्योतिष्टोमयाजी। तत्र करणं ज्योतिष्टोमं तेन इष्टवान् यागं कृतवान्। कर्तरि निनि प्रत्ययः। ज्योतिष्टोमयाजी याजिन् इत्यत्र अन्ते निनि प्रत्ययः। ज्योतिष्टोमयाजी इति प्रथमः। तत्र करणे उपपदे कर्तर्थे लिनि प्रत्ययः। करणमेव ज्योतिष्टोमम्। एवं कर्म प्रत्ययः ण्यत् कार्यमित्यत्र, पचनीयमित्यत्र अनीयर् प्रत्ययः कर्मार्थः तस्य। ज्योतिष्टोमयाजी इत्यत्र निनि प्रत्ययः कर्ता अर्थः। एते क्रियायोगम् अन्तरेण असन्तः। क्रियायोगं विना कथं प्रत्ययः भवति, कथम् अर्थं निश्चित्य प्रत्ययः आगच्छति। क्रियायोगम् अन्तरेण असन्तः तद्वाच्यतां, व्यापारस्य वाच्यतां बोधयन्ति। यतः विना क्रियां कारकत्वासम्भवेन तद्वाचकप्रत्ययस्यापि असम्भवात्। क्रियावाचकत्वं विना कारकत्व असम्भवः, एवञ्च कारकबोधक कारकवाचकप्रत्ययस्य अपि असम्भवः। कृधातोः अर्थरूपेण व्यापारः नास्ति चेत् तर्हि तत्र कार्यमित्यत्र कथं ण्यत् कर्मार्थे ण्यत् कर्मकारकार्थे ण्यत् प्रत्ययः आगच्छति। पचधातोः व्यापारः अर्थः नास्ति चेत् तत्र कथं कर्मार्थे अनीयर् प्रत्ययः आगच्छति। ज्योतिष्टोमयाजी इत्यत्र करणे उपपदे एव इडुधातोः लिनि प्रत्ययः कर्तर्थे, तत्र कथं लिनि प्रत्ययः आगच्छति।
अतः भावनायाः अर्थात् व्यापारस्य वाच्यत्वम् आवश्यकं धातोः तत्र आख्यातं नास्ति एतादृशकृत्प्रत्ययाः आगच्छन्ति तदानीं कश्चन प्रतिपादयितुं यत्नं करोति गम्यमानक्रिया अस्ति गम्यमानक्रियाम् आदाय कारकयोगः इति भाट्टाः कुमारिलभट्टस्य अनुयायिनः वदन्ति एतादृशस्थलेषु क्रिया गम्यते एवञ्च वाचकशब्दं विना अर्थज्ञानं भवति तर्हि अर्थः गम्यते इति वयं वदामः एवं गम्यमाना क्रिया अत्र अस्ति गम्यमानां क्रियाम् आदाय कारकयोगः इति भाट्टरीतिः न च भाट्टरीतिर्युक्ता न च गम्यमानक्रियाम् आदाय कारकयोगः इति भाट्टरीतिर्युक्ता आख्यातेऽपि तसात्वावत्वौ तत्रापि भावनायाः वाच्यत्वासिद्ध्यापत्तेः आख्यातेऽपि एवं कथयितुं शक्नुमः आख्याते तिङ्प्रत्यये भावना गम्यमाना इति कथयितुं शक्नुमः एवं तर्हि तत्रापि भावना वाच्या न स्यात् भावनायाः वाच्यत्व असिद्धिः तत्र पुनः असलिङ्गसङ्ख्यान्वयानुरोधात् कर्तृवाच्यत्वम् आवश्यकमिति तेन आक्षेपात् भावनाप्रत्ययः स्यादिति मतं तर्हि संख्यान्वयोपत्तये आख्यातेऽपि कर्ता वाच्यः स्यात् लिङ्गसङ्ख्यान्वययोगः अस्ति पाचकः इत्यत्र लिङ्ग अन्वयः अस्ति संख्यान्वयः अस्ति एवञ्च लिङ्गसङ्ख्यान्वय अनुरोधात् वाच्यत्वं कर्तृवाच्यत्वम् आवश्यकं पाचकः इत्यत्र तेन कर्त्रा आक्षेपात् भावनायाः प्रत्ययः पाचकः इत्यत्र पुनः कार्यमित्यत्र कर्मार्थे ण्यत् प्रत्ययः तत्र नपुंसकलिङ्गयोगः कार्यमित्यत्र कार्यः तर्हि पुल्लिङ्गयोगः कार्या इत्यत्र स्त्रीलिङ्गयोगः पुनः कार्यमित्यत्र एकत्वसङ्ख्यायाः योगः तद्वत् कार्ये इत्यत्र द्वित्वसंज्ञायोगः कार्याणि इत्युक्ते बहुत्वसंख्यायोगः एतत् सर्वम् ऊह्यं सर्वैः तादृशसंख्यायाः अन्वयार्थं लिङ्गस्य अन्वयार्थञ्च कर्त्रादीनां वाच्यत्वम् अस्ति तत्र तर्हि तेन आक्षेपात् भावनाप्रत्ययः कृदन्तस्थले इति मतं तर्हि संख्यान्वयोपत्तये आख्यातेऽपि कर्ता वाच्यः स्यात् यत्र कृत्प्रत्ययः अस्ति तत्र कृत्प्रत्ययस्य अर्थः कर्तृत्वं कर्मत्वम् इति स्वीकुर्मः तर्हि तत्र संख्यायाः कार्यं कार्ये कार्याणि इत्यादि प्रयोगे संख्यायाः कार्यः इत्यत्र पुंस्त्वस्य कार्या इत्यत्र स्त्रीत्वस्य च अन्यः तत्र कर्मत्वेन सम्भवति कर्मणि सम्भवति पाचकः इत्यत्र नुल्प्रत्ययस्य अर्थः कर्तृत्वं तर्हि तत्र कथं संख्यान्वयः लिङ्गान्वयश्च अतः संख्या
ലിംഗാന്വയാർത്ഥം തത്ര കർത്തൃകർമാദീനാം വാച്യത്വം അപേക്ഷിതം നതു കർത്തൃത്വകർമ്മത്വസ്യ അർത്ഥസ്വീകാരः. വസ്തുതः പാണിനിना तत्र प्रत्ययस्य अर्थः उक्तः एव अस्ति, कर्ता कर्म इत्यादि. मीमांसकाः आख्यातस्य तिङ्प्रत्ययस्य कर्ताद्यर्थनिरासाय केवल आख्यातस्वीकाराय तत्र कर्तृवस्य कर्तृत्वम् इत्यर्थं स्वीकुर्वन्ति, कर्मवलस्य कर्मत्वम् इत्यर्थं स्वीकुर्वन्ति इत्यादि. अतः तत्र कर्तरि इत्यनुवर्तते, कर्तरि इति अनुगृह्यते लः कर्मणि च अकर्मके लः कर्मणि च भावे च अकर्मकेभ्यः सूत्रे. तर्हि तत्र अनुगृह्यमाणपदं कर्तरि कर्तरिकृति सूत्रात्. अतः कर्तरिकृति इत्यत्रापि कर्तृत्वं कर्मत्वम् इत्यादि कस्मात् अर्थः न स्वीक्रियते आक्षेपः स्यात् इति कृत्वा ते वदन्ति तत्र कर्ता कर्म इत्याद्यर्थः स्वीकर्तव्यः एव. किं कारणं? संख्यादीनां लिङ्गसंख्यादीनाम् अन्वयार्थं. पुनः तेन कर्म कर्त्रा आक्षेपः कर्ता व्यापारं विना कर्ता अनुपन्नः इति कृत्वा तत्र व्यापारः आक्षिप्यते, भावना आक्षिप्यते. तत्र आक्षेपलब्धे व्यापारे कर्तुः अन्यः. एवम् अस्माकं मतमिति मीमांसकाः वदिष्यन्ति. तर्हि संख्यान्वयोपत्तये आख्यातेपि कर्ता वाच्यः स्यात्. पचति इत्यत्र तिप्रत्ययस्य अर्थः संख्या अपि अस्ति. ति इत्यत्र एकत्वसंज्ञा, तः इत्यत्र द्वित्वसंज्ञा, अन्ति इत्यत्र बहुत्वसंज्ञा. एवञ्च संख्यान्वयार्थं कर्तावाच्यः स्यात्. अन्यथा कथम् इति अस्माकं प्रश्नः. यदि कृदन्तस्थले लिङ्गसंख्यान्वयोपत्तये कर्तावाच्यः तेन कर्ता भावनायाः आक्षेपः भवति इति तर्हि तत्र आख्यातस्थले आख्यातार्थसंख्यायाः अन्वयाय कर्ता आवश्यकः. एवञ्च कर्ता वाच्यः स्यात्. पक्ववानित्यादौ कालकारक अन्वयानुरोधात् भावनायाः अपि वाच्यत्वस्य आवश्यकत्वाच्च इति भावः. पक्ववान् इत्यत्र कालस्य अन्वयः भूतकाले भवति कृतवतु प्रत्ययः. कालः कुत्र अन्वयति? कर्तरि न अन्वयति, काले अन्वयति. एवं तदर्थं कालस्य अन्वयार्थं कालस्य व्यापारः भावना आवश्यकः. पुनः कर्ता कारकं कर्तृकारकं कर्तृकारकस्य अन्वयार्थमपि भावना अपि वाच्या. एवं पक्वानित्यादौ कालकारक अन्वय अनुरोधात् भावनायाः अपि वाच्यत्वस्य आवश्यकत्वात्. अतः भावना वाच्या भवति. धातोः भावना वाच्या स्वीकर्तव्या. अपि न कृत्स्वपि इति अपि न. किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि.
അപിന ഹേത്വന്തരസമുച്ചയഃ. വ്യാപാരസ്യ ധാതുവാച്യത്വസ്വീകാരേ അപരഃ ഹേതുഃ സമുച്ചീയതേ അത്ര. തഥാ ഹി നഖൈഃ ഭിന്നഃ നഖഭിന്നഃ, ഹരിണാത്രാതഃ ഹരിത്രാതഃ. സമാസഃ കർത്തൃകരണേ കൃതാ ബഹുലം ഇതി സൂത്രേണ തത്പുരുഷസമാസഃ. തത്ര കർത്തൃകരണേ കർത്തൃസ്യ കരണാർത്ഥേ ച വിദ്യമാനം സുബന്ധം കൃതന്തേന സമസ്യത്തെ. एवं तत्र कर्तृकरणे इत्युक्तं. कृतन्तस्थले तत्र व्यापारः भावनार्थः नास्ति चेत् तर्हि तत्र कथम् अन्वयः, एवञ्च अन्वयं विना, एवञ्च तत्र परस्परयोगं विना कथं समासः भवेत्, समासः न स्यात्. पुरुषो राज्ञो भार्या देवदत्तस्येतिवत् असामर्थ्यात्. पुरुषो राज्ञः भार्या देवदत्तस्य. तत्र राजभार्या इत्यत्र समासः कस्मात् नास्ति. राज्ञः इत्यस्य भार्या इत्यनेन इति शब्देन सामर्थ्यं नास्ति, सामर्थ्याभावात्. राजभार्या इति प्रयोगः नास्ति. पुरुषः राज्ञः देवदत्तस्य भार्या. तत्र पुरुषो राजभार्या देवदत्तस्य इति प्रयोगः नास्ति. यतः भार्या राज्ञः नास्ति, अत्र भार्या देवदत्तस्य भवति. असामर्थ्यात् राज्ञः भार्या अनयोः समासः नास्ति. तद्वत् सामर्थ्यं नास्ति चेत् नखैः भिन्नः इत्यत्र. तत्र सामर्थ्यं कस्मात् नास्ति, तत्र भिदुधातोः अर्थः व्यापारः न भवति. तर्हि करणस्य नखैः इति करणस्य तत्र अन्वयः नास्ति. एवञ्च तत्र सामर्थ्याभावात् समासः न स्यात्. अतः तत्रापि धातोः अर्थः व्यापारः वाच्यः. न च अध्याहृतक्रियाम् आदाय सामर्थ्यं वाच्यं. दध्योदनो गुडसाना इत्यादिवत्. अन्यथा तत्रापि अन्नेन व्यञ्जनं भक्ष्येण मिश्रीकरणम् इति समासो न स्यादिति वाच्यम्. पूर्वपक्षः पुत्र हरिणात्रातः इत्युक्तस्थले हरित्रातः इति समासः कथं भवति. तत्र व्यापारः नास्ति, क्रिया नास्ति. एवं तर्हि कारणं हरिणा इति कर्ता न अन्वयति, नखैः भिन्नाः इत्यत्र कारणं न अन्वयति. अतः अध्याहृतक्रियां स्वीकृत्य क्रिया अध्याह्रियते. एवञ्च भेदसाधकम् अस्ति क्रियारूपम् इति कृत्वा तादृशक्रियारूपस्य अध्याहारेण समासः साधयितुं शक्यते इति चेत् उचितं नास्ति. तत्र तादृशसमासाः सन्ति वा अध्याहारेण इति चेत् दध्योदनः गुडधानाः. देधि तत्र दध्ना एवञ्च दधि संस्कृतम् अथवा दधि दध्ना
सम्बद्धं मिश्रितम् अस्ति ओदनम् अस्ति एवञ्च दध्ना एवञ्च ओदनस्य सम्बन्धः अन्येन व्यञ्जनं समस्यते भक्ष्येन मिश्रीकरणम् इति समासः अस्ति एवञ्च गुडधानाः गुडसम्मिश्राः धानाः गुडधानाः तत्र कथं समासः तत्र समासः विध्यानर्थख्याद् अगत्य स्वीक्रियते विधिः तत्र अध्याकृतक्रिया नास्ति चेत् तर्हि अन्येन व्यञ्जनमिति समासविधिः व्यर्थः स्यात् भक्ष्येण मिश्रीकरणम् इति विधिः अपि व्यर्थः स्यात् अतः तत्र अन्या गतिः नास्ति इति कृत्वा तत्र अध्याहृतां स्वीकृत्य समासं वदामः हरिकृतम् इत्यादौ साक्षात् धात्वर्थ अन्वयेन उपपद्यमानस्य कर्तृकरणे इत्यस्य आक्षेपेण परस्पर असम्बन्धे प्रवृत्त्ययोगात् कर्तृकरणे कृताबहुलम् इति सूत्रस्य कुत्र विषयः कः विषयः यदि नखैः भिन्नः हरिणात्रातः इत्यादिषु व्यापार अभावात् समासः न भवति तर्हि कुत्र सूत्रस्य कर्तृकरणे कृताबहुलम् सूत्रस्य चारितार्थ्यं स्यात् इति प्रश्नः तर्हि हरिणा कृतं हरिकृतं तत्र कृ धातुः अस्ति कृधातोः अर्थः अस्ति भावना अतः तत्र साक्षात् धात्वर्थे अन्यः भवति कर्तुः तद्वदेव बाणकृतं बाणेन कृतं बाणकृतं तत्र अपि तद् बाणहतः इत्यत्र तत्र क्रियापदस्य कथम् अध्याहारः नास्ति परन्तु नखैः कृतः इति प्रयोगः अस्ति तर्हि तत्र कृधातुः अस्ति कृधातोः अर्थः भावना अस्ति अतः अन्यः सम्भवति एवञ्च कर्तृकरणे कृताबहुलम् इति सूत्रस्य चारितार्थ्यं हरिकृतं नखकृतम् इत्यादि स्थलेषु सम्भवति अतः नख भिन्नः हरित्रातः इत्यादि समासः न स्यात् तत्रापि समासः साधनीयः तर्हि तत्र धातोः त्राधातोः पितुधातोश्च व्यापारः अपि अर्थः वाच्यः एवं परस्पर असम्बन्धे प्रवृत्त्ययोगात् कर्तृकरणे इत्यस्य आक्षेपेण परस्परसम्बन्धे प्रवृत्त्ययोगः यतः साक्षात् यत्र अन्यः अस्ति हरिणा कृतम् इत्यत्र अतः हरिकृतम् समासः साक्षात् अन्येन भवति एवञ्च आक्षेपेण हरित्रातः नखैर्भिन्नः इत्यादौ समासकरणं नैव सम्भवति पुनः सामर्थ्यम् अन्यथा व्याख्यातुं शक्यते
इति पूर्वक्षी वदेत्। एकक्रियान्वयित्वमेव सामर्थ्यम् एवं न शङ्क्यं, न च एकक्रियान्वयित्वमेव सामर्थ्यमिति शङ्क्यम्। असूर्यं पश्याः इत्यादेः असमर्थसमासत्वानापत्तेः इष्टावत्तौ कृतः सर्वो मृत्तिकेत्यत्र कृतसर्वमृत्तिकः इत्यापत्तेः। एकक्रियान्वयित्वमेव सामर्थ्यम् एवञ्च पदयोः अर्थयोः एकस्यां क्रियायाम् अन्वयित्वम् एव सामर्थ्यम् इति स्वीकुर्मः इति तदेव सामर्थ्यं। यत्र तादृशसामर्थ्यमस्ति तत् समासः इति स्वीकुर्मः इति वदामः तर्हि असूर्यं पश्याः राजदाराः इति प्रयोगस्य सर्वैरपि असमर्थसमासत्वम् अङ्गीक्रियते। सूर्यं न पश्यन्ति इत्यत्र नञः कुत्र अन्वयः? नञः सूर्येण अन्वयः नास्ति, दृश्यसादौ अन्वयः। सूर्यं न पश्यन्ति, तत्र समासः कथम् असूर्यं पश्य इति समासः भवति? असूर्यललाटयोः एवञ्च दृश्यतपोः तत्र तत्र प्रत्ययविधानमस्ति। एवञ्च कृत्प्रत्ययविधानेन तत्र असूर्यशब्दस्यापि असामर्थ्येपि समासं स्वीकुर्मः। एवञ्च असूर्यं पश्याः इति असमर्थसमासः सूत्रविधानसामर्थ्यात् प्रत्ययविधानसामर्थ्यात्। यदि एकक्रियान्वयित्वमेव एवञ्च पश्यन्ति इति क्रियायां सूर्यशब्दस्य अन्वयः नञः अपि अन्वयः एवञ्च एकक्रियान्वयित्वं द्वयोः अपि नञ्पदस्य अर्थस्य सूर्यपदार्थस्य च। अतः तत्र सामर्थ्यमस्ति इति वयं वदामः तर्हि असमर्थसमासः इति सर्वैः अङ्गीकृतस्य असमर्थसमासत्वं नास्ति इति आगमिष्यति। इष्टावत्तिः इति इष्टमेव आबध्यते, असमर्थसमासः इति मास्तु। असूर्यं पश्याः इति समर्थसमासः इति स्वीकुर्मः, तत्र दोषो नास्ति इति वदन्ति तर्हि अन्यत्रापि यत्र सामर्थ्यं नास्ति परन्तु एकक्रियान्वयित्वमस्ति तत्र समासः भविष्यति। कुत्र? कृतः सर्वो मृत्तिकया, कृतः सर्वो मृत्तिकया, कृतसर्वमृत्तिकः प्रयोगः नास्ति। एवञ्च कृतः सर्वः एवञ्च सर्व इत्यस्य कृतः इत्यत्र अन्वयः अस्ति। मृत्तिकया इत्यस्य करणकारकस्यापि कृतः इत्यत्र अन्वयः अस्ति। एवञ्च एकक्रियायाम् अन्वयः अस्ति सर्वशब्दस्य मृत्तिकाशब्दस्य अर्थस्य। एवं तर्हि कृतसर्वमृत्तिकः इति प्रयोगः भविष्यति। तत्रापि सामर्थ्यमस्ति, एकक्रियान्वयित्वम्, अतः समासः अस्तु इति वक्तव्यं स्यात्, समासः साधु इति वक्तव्यं स्यात्। तदानीं यः एवम् उक्तवान्
एकक्रियान्वयित्वं सामर्थ्यमिति उक्तवान् सः वदेत् असूर्यं पश्याः इत्यत्र समासः भवति तत्र समासविधायकशास्त्रमस्ति तत्र उपपदत्वेन असूर्यमिति स्वीकृत्य तत्र धातोः प्रत्ययविधानम् उपपदस्य समासः भवति कृदन्तेन अत्र तु कथम् अत्र समासविधायकं शास्त्रं किं कृतः सर्वो मृत्तिकया इत्यत्र अस्ति एव सहसुपा इति सूत्रमस्ति सुबन्तेन सह सुमन्दं समस्यते समर्थेन सुबन्तेन सह सुबन्तं समस्यते अत्र सामर्थ्यं नास्ति इति कृत्वा समासः न भवति इति वयं वैयाकरणाः वदामः परन्तु एकक्रियान्वयित्वं सामर्थ्यम् अस्ति तर्हि तत्र सामर्थ्यम् अस्ति इति कृत्वा तत्र समासः स्यात् परन्तु तादृशसमासः न इष्टः न केवलं वैयाकरणानां मीमांसकानामपि पुनः भावना तिङर्थः इत्युक्तं भावनायाः तिङर्थत्वे दोषः अस्ति भावनायाः तिङर्थत्वे भावयति घटमिति वद भवति घटमित्यपि स्यात् धात्वर्थ फलाश्रयत्वरूप कर्मत्वसत्वात् भावयति घटम् इत्यत्र भवति घटः इत्यत्र कर्ता भवति घटः निजन्तस्थले केवलप्रयोगे यः कर्ता अस्ति तस्य कर्मत्वं निजन्ते परन्तु घटः भवति इत्यत्र भवति इत्यत्र धातुः अस्ति धातोः अर्थः फलं भवति सत्ता एवञ्च सत्तायाः आश्रयः भवति धात्वर्थ सत्तारूप फलस्य आश्रयः भवति घटः इत्यतः फलाश्रयः कर्म इति घटस्य कर्मत्वं यदि कर्म भवति तर्हि तत्र द्वितीय अनुक्ते कर्मणि द्वितीय एवञ्च घटं भवति इत्यपि स्यात् धात्वर्थफलाश्रयत्वरूपकर्मत्वसत्वात् घटस्य न च आख्यातार्थव्यापाराश्रयत्वेन कर्तृत्वात् तत्संज्ञया कर्मसंज्ञाया बाधात् न द्वितीयेति वाच्यम् तत्र कस्मात् तत्र द्वितीया न भवति इति मीमांसकाः किं वदिष्यन्ति मीमांसकाः आख्यातार्थव्यापाराश्रयत्वेन कर्तृत्वात् तत्संज्ञया कर्मसंज्ञायाः बाधः अतः द्वितीया न कर्मसंज्ञाभिः फलाश्रयत्वेन भवति परन्तु आख्यातार्थव्यापारः अस्ति आख्यातार्थव्यापारस्य आश्रयः भवति अतः कर्ता अस्ति एवञ्च तादृशव्यापारस्य आश्रयः भवति घटः इत्यनेन कर्तृत्वम् एवञ्च कर्तृत्वेन कर्मसंज्ञायाः बाधः अतः द्वितीया न भवति कर्मत्वं नास्ति कर्तृत्वम् अस्ति इति द्वितीया नास्ति इति एवं वक्तुं शक्यते वा एवं न वाच्यम् आख्यातार्थव्यापाराश्रयस्य कर्तृत्वे
पाचयेति देवदत्तो विष्णुमित्रेण इत्यत्र विष्णुमित्रस्य अकर्तृत्वापत्तौ तृतीय अनापत्तेः आख्यातार्थव्यापाराश्रयस्य कर्तृत्वे पाचयेति देवदत्तो विष्णुमित्रेण इत्यत्र विष्णुमित्रस्य अकर्तृत्वापत्तौ तृतीया अनापत्तेः आख्याताश्रयः कर्ता। तर्हि पाचयति इत्यत्र तिङ् प्रत्ययस्य अर्थः व्यापारः, तस्य आश्रयः कर्ता। सः कर्ता कः अस्ति? सः कर्ता तादृशकर्तुः प्रथमान्तपदे देवदत्तपदे अन्यः एवं देवदत्तः पाचयति, विष्णुमित्रः पचति, विष्णुमित्रेण देवदत्तः पाचयति। एवं कर्तृत्वं केवलं देवदत्तस्य। विष्णुमित्रस्य कर्तृत्वं कथं भवति? विष्णुमित्रस्य आख्यातार्थव्यापाराश्रयत्वं नास्ति, अतः कर्तृत्वमपि नास्ति। एवं तर्हि विष्णुमित्रेण, विष्णुमित्रः कर्ता भवति, तर्हि कर्ता अन्यथा अनुक्तः इति कृत्वा तत्र तृतीया भवितुमर्हति, कर्तृकरणस्तृतीया। परन्तु तदर्थं कर्तृत्वम् आवश्यकम्। आख्यातार्थ व्यापाराश्रयत्वमेव कर्तृत्वं। तर्हि तादृशकर्तृत्वम् अत्र देवदत्तस्य एव, न तु विष्णुमित्रस्य। अतः देवदत्तः विष्णुमित्रेण पाचयति इत्यत्र विष्णुमित्रेण इति कर्तृत्वे तृतीया न स्यात्, तृतीया अनापत्तिः। ग्रामं गमयति देवदत्तो विष्णुमित्रम् इत्यत्र विष्णुमित्रस्य अकर्तृत्वापत्तौ ग्रामस्य गिमिकर्मत्व अनापत्तेश्च। तत्र ग्रामं गमयति देवदत्तः विष्णुमित्रं, विष्णुमित्रं ग्रामं गमयति। गमिधातोः अर्थः व्यापारः अस्ति। व्यापारस्य कर्ता कः अस्ति? विष्णुमित्रः। विष्णुमित्रः गच्छति, ग्रामं गच्छति। कः प्रेरयति? देवदत्तः प्रेरयति। एवञ्च गमयति, गमयति इत्यत्र आख्यातं तिङ्प्रत्ययः। तस्य अर्थः व्यापारः, भावना। तस्य आश्रयः कः? तस्य आश्रयः देवदत्तः। एवञ्च आख्यातार्थव्यापाराश्रयः न भवति विष्णुमित्रः। अतः विष्णुमित्रस्य कर्तृत्वं नास्ति। कर्तृत्वं नास्ति इत्यतः केवलप्रयोगे कर्ता इत्यर्थकस्य प्रयोजकक्रियायां कर्मत्वम् इति रीत्या तत्र विष्णुमित्रं गमयति। विष्णुमित्रस्य तत्र गमिकर्मत्वं, तत्र ग्रामस्य गमिकर्मत्वं कथं भवति? तद्वत् गमिकर्मत्वं कथं भवति? गमिकर्मत्वं विष्णुमित्रस्य कर्तृत्वम्, एवञ्च
ग्रामस्य कर्तुः ईप्सितमं कर्म इति कर्मत्वं विष्णुमित्रः कर्ता न भवति तर्हि विष्णुमित्रस्य ईप्सितमम् इति कृत्वा ग्रामस्य कर्मत्वं न स्यात् एवञ्च तादृशप्रयोगः अपि न स्यात् तथा च ग्रामाय गमयति देवदत्तो विष्णुमित्रम् इत्यपि न स्यात् गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनध्वनि इति गत्यर्थकर्मण्येव चतुर्थी विधानात् गत्यर्थ गमनार्थकधातोः कर्मणि चतुर्थी विधानमस्ति तत्र ग्रामाय गमयति देवदत्तः विष्णुमित्रं गमि कर्मत्वं गमधातोः फलमस्ति इदानीं तत्र विष्णुमित्रं ग्रामाय गमयति गमिकर्मत्वम् अस्ति तर्हि चतुर्थी चेष्टायां चेष्टा अस्ति तर्हि तत्र ग्रामाय गमयति इति प्रयोगः आगच्छति ग्रामाय गमयति ग्रामं गमयति इति तद् ग्रामाय गमयति इत्यपि प्रयोगः आगच्छति द्वितीया भवति चतुर्थ्या भवति परन्तु गत्यर्थकर्मण्येव चतुर्थी विधानम् अत्र विष्णुमित्रस्य कर्तृत्वं विष्णुमित्रस्य क्रियया आप्तुम् इष्टतमं गमनक्रिया आप्तुम् इष्टतमं विष्णुमित्रः कर्ता भवति चेदेव विष्णुमित्रस्य क्रियया ईप्सितमत्वं ग्रामस्य भवति इदानीं विष्णुमित्रः कर्ता न भवति किं कारणं गमयति इत्यत्र आख्यातस्य अर्थः यः व्यापारः तस्य आश्रयः एव कर्ता भवितुमर्हति भवतां मते अतः तस्य कर्तृत्वं नास्ति तस्य ईप्सितमत्वेन ग्रामस्य कर्मत्वं नास्ति अतः तत्र गत्यर्थकर्मणि द्वितीयाचतुर्थ्यौ चेष्टायाम् अनध्वनि इति चतुर्थी न स्यात् एतेन निजन्ते आख्यातार्थे उभयं तदाश्रयत्वात् देवदत्तयज्ञदत्तयोः कर्तृतेति अपास्तम् निजन्ते आख्यातार्थे उभयं निजन्तं गमयति तत्र गमयति इत्यत्र आख्यातार्थः अस्ति आख्यातार्थः उभयं किम् आख्यातार्थः फलं व्यापारश्च तदाश्रयत्वात् देवदत्तयज्ञदत्तयोः कर्तृता इदानीं गमयति इत्यत्र तिङ्प्रत्ययस्य अर्थः फलं व्यापारश्च एवञ्च तदरीत्या तद्वत् तत्र केवलक्रिया अपि तत्र अस्ति प्रयोजकक्रिया अपि अस्ति एवं तत्र व्यापारः अस्ति तद् तस्मिन् व्यापारे अन्वयात् देवदत्तयज्ञदत्तयोः कर्तृत्वं देवदत्तयज्ञदत्तयोः कर्तृत्वम् इति यदुच्यते तदपि उक्तरीत्या साधयितुं न शक्यते किञ्च तस्मिन् प्रयोगे यः आख्यातार्थः इत्यस्य आवश्यकत्वेन आख्यातशून्ये देवदत्तः पक्वता इत्यादौ देवदत्तस्य अकर्तृत्वापत्तेः आख्यातार्थः भावना अस्ति
आख्यातार्थस्य आश्रयः कर्ता एवञ्च देवदत्तः पक्वता इत्यत्र तत्र आख्यातं नास्ति। धातोः अर्थः फलम् एवञ्च तत्र तृच् प्रत्ययस्य अर्थः कर्ता अस्ति। तत्र कर्तृत्वं कृतिः इति तत्र भावना अस्ति इति कथयितुं शक्यते। परन्तु तेषां मते आख्यातार्थव्यापाराशयत्वेन कर्तृत्वमिति अङ्गीकुर्वन्ति। अत्र आख्यातार्थव्यापारः साधयितुं न शक्यते, आख्यातं नास्ति इत्यतः। अतः देवदत्तः पक्ता इत्यत्र देवदत्तः कर्ता न स्यात्। अतः देवदत्तः पक्ता इति प्रयोगः अपि न स्यात्। पुनः सूत्र अनुभवत्तिमपि मानत्वेन प्रदर्शयन् उक्तार्थस्य स्वत्प्रेक्षितत्वं निरस्यति। भूषणकारः वदति अस्माभिः उक्तं किं व्यापारवाचित्वम् अस्ति धातोः इति। व्यापारः धात्वर्थः इति। तत्र इदानीं प्रमाणम् अन्यथा सूत्रस्य अनुवर्तिः स्यात्। किं तद्? भूवादयो धातवः। भूषणसारं पठामः। धातुसंज्ञाविधायकं भूवादयो धातवः इति सूत्रम्। तत्र भूश्च वाश्चेति द्वन्द्वः। आदिशब्दयोः व्यवस्थाप्रकारवाचिनो रेकशेषः। तथा च भूप्रभृतयो वासदृशाः धातवः इत्यर्थः। तच्च क्रियावाचकत्वेन तथा च क्रियावाचकत्वे सति भ्वादिगणपक्षितत्वं धातुत्वं पर्यवसन्नम्। अत्र क्रियावाचित्वमात्रोक्तौ वर्जनादिरूपक्रियावाचके हिरुक् नानेत्यादौ अतिव्याप्तिरिति भ्वादिगणपक्षितत्वम् उक्तम्। धातुसंज्ञाविधायकं सूत्रं भवति भूवादयो धातवः। भूश्च वाश्च भूवौ। आदिश्च आदिश्च आदि। प्रथमः आदिशब्दः व्यवस्थावाची एवञ्च तादृश व्यवस्थावाचिना भू इत्यारभ्य पठिताः शब्दाः गणपठिताः शब्दरूपाणि सन्ति। तेषां धातुसंज्ञा भवति। वयं जानीमः दशसु गणेषु धातवः विहिताः। तत्र भू आरभ्य दशमगणपर्यन्तं दशमगणस्य अन्तिमधातुपर्यन्तं ये सन्ति ते सर्वे एकस्मिन् गणे अन्तर्भवन्ति इति कृत्वा भू इत्यादि गणः एवञ्च भू इति तत्र शब्दः आरम्भे आदिः अस्ति एवञ्च व्यवस्थावाची आदिशब्दः अस्ति। तादृश आदिशब्दं योजयित्वा भ्वादयः इत्यर्थे एकः आदिशब्दः। केवलं प्रथमगणः इति न, दशसु अपि गणेषु विद्यमानाः सर्वे
शब्दरूपाणि भ्वादिगणपठितानि। एवञ्च आदिशब्दः तत्र व्यवस्थावाची। प्रकारवाची द्वितीयः आदिशब्दः वा धातुः आदिः प्रकारः एवञ्च वा प्रकारः एवञ्च प्रकारत्वं कथमस्ति इति चेत् प्रकारवाची तत्र द्वितीयः आदिशब्दः तत्र सादृश्यं वा सादृश्यं कथं भवति तत्र सादृश्यं वा सदृशाः भूप्रभृतयः भू इत्यारभ्य पठिताः शब्दाः गणपठिताः शब्दाः वा सदृशाः सादृश्यं भू तत्र क्रियावाची एषा क्रियावाची पच कृत क्रियावाची एवञ्च क्रियावाचित्वेन वा इति धातोः वा वायुः आदि इत्यादि प्रयोगेण वयं जानीमः तत्र चलनरूपः अर्थः व्यापारः स्पष्टः। अतः तत्र क्रियायाः स्पष्टत्वात् सादृश्यनिर्णयः क्रियावाचित्वेन एवं क्रियावाचिनः भ्वादयः धातवः भूप्रभृतयः वा सदृशाः भ्वादयः वा प्रकाराः शब्दाः धातवः एवञ्च भू इत्यादिगणे पठिताः शब्दाः क्रियावाचिनः धातवः एवञ्च क्रियावाचकत्वेन एव सादृश्यं तत्र पठितानां सर्वेषामपि समानत्वं सादृश्यं क्रियावाचित्वेन। एवञ्च किं सञ्जातं क्रियावाचकत्वे सति भ्वादिगणपठितत्वं धातुत्वं पर्यवसन्नं। क्रियावाचकत्वे सति भ्वादिगणपठितत्वम् अत्र क्रियावाचित्वमात्रोक्तौ किमर्थम् एवं उभयं स्वीक्रियते धातुलक्षणे भ्वादिगणपठित्वम् इति अपि तदेव पर्याप्तं वा अथवा वादि क्रियावाचित्वं पर्याप्तं वा क्रियावाचित्वं धातुत्वमिति पर्याप्तं वा नैव क्रियावाचित्वमात्रोक्तौ वर्धनादिरूपक्रियावाचके हिरुक् नाना इत्यादौ अधिव्याप्तिः स्यात्। हिरुक् नाना च वर्धने वर्धनार्थे निपातः भवति हिरुक् अव्ययं नाना इत्यव्ययमस्ति वर्धनार्थे एवञ्च तत्र धातुत्वं स्यात् हिरुक् इत्यस्य धातुत्वं स्यात् भ्वादिगणपठितत्वं तत्र लक्षणे विशेषणतया नास्ति तर्हि हिरुक् नाना इत्यादीनामपि धातुत्वं स्यात् यतः तेषाम् अपि हिरुक् नाना इत्यादीनामपि क्रियावाचित्वमस्ति वर्धनं क्रियावाचित्वमस्ति परन्तु भ्वादिगणपठितत्वं गणपठितत्वं नास्ति। अतः भूवादीनां क्रियावाचिनां यत् धातुत्वम् आगच्छति तादृशधातुत्वं यत्र गणपठितत्वं नास्ति तेषां न स्यात्। हिरुक् इत्यादीनां वर्धनाद्यर्थे सत्यपि धातुत्वनिरासाय भ्वादिगणपठितत्वं तदर्थमेव भूवादयो धातवः इति
सूत्रं। पुनः एवं तर्हि भ्वादिगणपठित्वमेव अस्तु, दोषः अस्ति वा? तावन्मात्रोक्तौ चाह सर्वनाम अव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्थितं कारिका। सर्वनाम अव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण गणपाठमात्रेण युक्तम् इति आकरे महाभाष्ये स्फुटम्। गणपठितत्वमात्रोक्तौ सर्वनाम अव्ययानामपि धातुत्वं स्यात्। किं कारणं? सर्वनाम सर्वादीनि सर्वनामानि गणपठितत्वम् अस्ति। एवञ्च गणपठितत्वं धातुत्वमिति कथयितुं न शक्यते। किं कारणं? तथा च याः पश्यसि इत्यादौ आतोः धातोः इत्याकारलोपापत्तिः याः इत्यस्य या इति अस्ति। यच्छब्दः गणपठितः, यच्छब्दः तत्र यद् इति तत्र तस्य व्यापारवाचित्वं नास्ति, गणपठितत्वम् अस्ति। पुनः यच्छब्दस्य स्त्रीलिङ्गे तदाद्यत्वे पररूपे या इति तत्र यच्छब्दात् किप् इत्यादि प्रत्यययोगे सर्वलोपिनः प्रत्ययस्य योगे यथा भवति तथैव अत्रापि आगच्छति वा न वा? तथापि न, परन्तु अत्र तिङः आवश्यकता नास्ति, अन्यप्रत्ययस्यापि आवश्यकता नास्ति। एवमपि यच्छब्दस्य स्त्रीलिङ्गे द्वितीया बहुवचने, यच्छब्दस्य स्त्रीलिङ्गे द्वितीया बहुवचने तत्र या इत्यतः शस्, यत्प्रत्ययस्य शस् प्रत्यये परे द्वितीया बहुवचने शस् प्रत्यये परे त्यदादीनाम् अत्वे पररूपे इदानीम् अकारान्तत्वं सम्भवति इति कृत्वा अजाद्यष्टापिति टापि कृते या इति रूपम् इदानीम् आगच्छति। या इति धातुपाठेपि अस्ति, या याप्रापणे धातुपाठे अस्ति। इदानीं यत्प्रत्ययस्य त्यजाद्यत्वे पररूपे स्त्रीप्रत्यये टापि कृते या इति भवति इति कृत्वा या इत्यस्य भ्वादिगणेपि पाठः अस्ति इति कृत्वा या इत्यस्य इदानीं धातुत्वं भवितर्हि तत्र या अस्ति स्थिते आतो धातोः विश्वपाशब्दस्य आकारान्तस्य यथा विश्वपः इति रूपं भवति द्वितीया बहुवचने, तथा याः पश्यसि इत्यत्र अपि यः इति अनिष्टं रूपम् आपद्येत। एवञ्च आकारलोपेन आतो धातोः इति या इत्यस्य आकारलोपेन यः इति रूपापत्तिः। ननु लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तश्चैव ग्रहणात् न सर्वनामिनः ग्रहणं तस्य लाक्षणिकत्वात् इत्यतः। एवं तर्हि तत्र अस्माकं समाधानं भविष्यति। किं? लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तश्चैव ग्रहणम्। इदानीं या इति अस्ति,
एवञ्च या इति कथम् आगच्छति यच्छब्दस्य त्यदादीनामः इति अत्वे पररूपे टाप्रत्यये च लक्षणेन शास्त्रेण या इति रूपम् आगच्छति लक्षणप्रयोगेण एवञ्च आगतं लाक्षणिकम् एवञ्च या इति अत्र लाक्षणिकं रूपं पुनः धातुपाठे या इत्यस्ति भ्वादिगणे या इत्यस्ति सः प्रतिपदमुक्तः एवञ्च लाक्षणिकः प्रतिपदोक्तश्च अस्ति तर्हि लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् एवञ्च धातुत्वं लाक्षणिकस्य न भवति प्रतिपदोक्तस्यैव भवति इति याप्रापणे इति या शब्दः गणे अस्ति तस्यैव धातुत्वं भवति अतः एवं तर्हि या इति मास्तु तत्र लक्षणप्रतिपदोक्तपरिभाषया समासानं वक्तुं शक्यते अतः वा इति यावादीनां प्रसङ्गतः या वा सर्वनाम त्यक्त्वा वा इति अव्ययमस्ति वेत्यादि वा इत्यादि यावादीनाम् इति अव्यये वा इत्यादौ अतिप्रसङ्गः किं कारणं तादृशस्यैव गणे पाठेन विकल्पार्थकस्य एव अव्ययत्वं वा इत्यस्य भ्वादिगणे वा इत्यस्ति तत्र वा इति तत्र विकल्पार्थे न वा गतिगन्धन्योः इत्यस्ति परन्तु गणे वा इत्येव पाठः अतः निर्णय असम्भवः अतः विकल्पार्थकः वा इति स्वीकृत्य वाति इति प्रयोगः स्यात् तदानीं वयं वदामः वा इत्यस्ति तत्र धातुपाठे अपि वा इत्यस्ति धातुपाठे वा गतिगन्धनयोः इति अर्थः उक्तः एवञ्च गतिगन्धनार्थनिर्देशः नियामकः भवति तस्य एवञ्च तस्यैव गतिगन्धनार्थस्यैव वा इत्यस्य अत्र धातुत्वम् एवञ्च वादि गच्छति इत्यर्थे एव वा शब्दस्य धातुत्वं विकल्पार्थे अव्ययमध्ये पठितस्य वा इत्यस्य धातुत्वं नास्ति अतः विकल्पार्थे वाति इति प्रयोगः न भवति इति कथयितुं शक्नुमः परन्तु एवं कथं कथयितुं शक्यते धातुपाठे अर्थः न निर्दिष्टः अर्थ अनादेशनात् इति भाष्यकारेण उक्तम् अतः तादृशभाष्यपर्यालोचनया अर्थः आधुनिककल्पितः अर्थनिर्देशः आधुनिकः धातुपाठे भूसत्तायाम् एषवृत्तौ इत्यादिरीत्या आचार्येण पाणिनिना धातुपाठः न कृतः भू एध भ्वेद पच् इत्यादिरीत्या केवलम् अर्थरहितधातूनामेव तत्र पाठः अतः अर्थनिर्देशः न नियामकः वा इत्यस्ति वा अव्ययमपि अस्ति वा धातुः अपि अस्ति परन्तु भ्वादिगणे वा इति दर्शनात्
भुवादिगणपठितत्वं धातुत्वम् इति वयं स्वीकुर्मः तर्हि अत्र विकल्पार्थस्य वा इत्यस्यापि धातुत्वं स्यात्। एवञ्च विकल्पार्थे वाति इति प्रयोगः अपि स्यात्। अतः गणपठितत्वं भुवादिगणपठितत्वं धातुत्वमिति कथयितुं न शक्नुमः। अतः उभयमपि स्वीकर्तव्यं। भुवादिगणपठिताः वा सदृशाः अर्थात् क्रियावाचिनः धातवः इति धातुलक्षणं वक्तव्यम्। एवञ्च भाष्योक्तधातुलक्षणस्य धातुत्वार्थं भाष्योक्तिरेव सर्वत्र प्रमाणम्। अतः तदर्थं धातोः व्यापारवायित्वमपि आवश्यकम्। अतः तादृश अपि धातुत्वं प्रमाणमस्ति। इदानीं सिद्धं किं भुवादिगणपठितत्वे सति क्रियावाचित्वं धातुत्वम् इति सिद्धम्।